एतावन्दं समयं सर्वापत्भोऽपि रक्षणं कृत्वा ग्रामस्य परमिदानीं ताडस्त्यं केन वहसि दुर्गाम्ब। अपराधा बाहुश खलु पुत्राणां प्रतिपदं भवन्त्येव। को वा सहते लोके सर्वांस्तान् मातरं विहायैकाम्। मा भज दुर्गे ताडस्यं पुत्रकेषु दीनेषु। के वा गृह्णन्ति सुधान् मात्रा त्यक्तान् वदाम्बिके लोके। इतः परं वा जगदाम्ब जातु ग्रामस्य रोगप्रमुखावधोऽस्य। न सुस्त्या कुर्वचलां कृपामित्यर्थानां मे सफलीकुरुष्य। पापहीनजनदावनदक्षा सन्ति निर्जरवरा न कियन्दः। पापपूर्णजनरक्षणदक्षास्त्यां विना भुवि परां न विलोके।